श्रीलक्ष्मीनारायण स्तोत्र। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुंठ निवासिन केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शंखचक्र गदा पद्म धर श्रीवत्सलांछन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दान धर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे। श्रीलक्ष्मी नृसिंह स्तोत्रम्। श्रीनृसिंहः परं ब्रह्म श्रीनृसिंहः परशिवः नृसिंहः परमो विष्णुः नृसिंहः सर्वदेवता। नृशब्देनोच्यते जीवः सिंहशब्देन च स्वरः तयोरैक्यं श्रुतिप्रोक्तं यः पश्यति स पश्यति। नृसिंहदेव जायन्ते लोकः स्थावरजङ्गमाः नृसिंहेनैव जीवन्ते नृसिंहे प्रविशन्ति च। नृसिंहो विश्वमुत्पाद्य प्रविश्य तदनन्तरं राजभिक्षुस्वरूपेण नृसिंहस्य स्मरन्ति ये। नृसिंहात् परमं नास्ति नृसिंहं कुलदेवतं नृसिंह भक्ता ये लोके ते ज्ञानीनमितितराः। विरक्ता दयया युक्ताः सर्वभूतसमीक्षणाः न्यस्तसंसारयोगेन नृसिंहं प्राप्नुवन्ति ते। माहात्म्यं यस्य सर्वे अपि वदन्ति निगमागमाः। नृसिंहः सर्वजगतां कर्ता भोक्ता न चापरः। नृसिंहो जगतां हेतुः बहिर्याया अवलम्बनः मायया वेदितात्मा च सुदर्शन समाक्षरः। वासुदेवो मयातीतो नारायण समप्रभ निर्मलो निरहंकारो निर्माल्यो यो निरञ्जनः। सर्वेषां चापि भूतानां हृदयाम्भोजवासकः अतिश्रेष्ठः सदानन्दो निर्विकारो महामतिः। चराचरस्वरूपी च चराचरनियामकः सर्वेश्वरः सर्वकर्ता सर्वात्मा सर्वगोचरः। नृसिंह एव यः साक्षात् प्रत्यगात्मा न संशयः। केचिन मूढा वदन्त्येवमवतारमनीश्वरम् नृसिंह परमात्मानं सर्वभूतनिवासिनं तस्य दर्शनमात्रेण सूर्यस्यालोकवद् भवेत्। सर्वं नृसिंह एवेति संग्रहात्मा सुदुर्लभः। नारसिंहः परं दैवं नारसिंहो जगद्गुरुः। नृसिंहेति नृसिंहेति प्रभाते ये पठन्ति च तेषां प्रसन्नो भगवान् मोक्षं सम्यक् प्रयच्छति। ओंकारेभ्यश्च पूतात्मा ओंकारैकप्रबोधितः। ओंकारो मन्त्रराजश्च लोके मोक्षप्रदायकः। नृसिंह भक्ता ये लोके निर्भया निर्विकारकाः तेषां दर्शनमात्रेण सर्वपापः प्रमुच्यते। सकारो जीववाची स्यादिकारः परमेश्वरः। हकाराकार येरैक्यं महावाक्यं ततो भवेत्। ओंकारजा प्रेतमुक्तिः काश्यां मरणं तथा नृसिंहस्मरणादेव मुक्तिर्भवति नान्यथा। तस्मात् सर्वप्रयत्नेन मन्त्रराजमीति ध्रुवं सर्वेषां चापि वेदानां देवतानां तथैव च सर्वेषां चापि शास्त्राणां तात्पर्यं नृहरौ हरः। श्रीरामपतिनीयस्य गोपालस्यापि तापिनः नृसिंहतापनीयस्य कलां नार्हति षोडशीं। श्रीमन्मन्त्रराज नृसिंहस्य प्रसादतः नृसिंहो नमस्तुभ्यं नृसिंहः प्रसीद मे। नृसिंहो भगवान् माता नृसिंहः पिता मम।
नरसिंहो मम पुत्रश्च नरकात् त्रायते यतः सर्वदेवात्मको यश्च नरसिंहः प्रकीर्तितः अश्वमेधसहस्राणि वाजपेयशतानि च काशीरामेश्वरादीनि फलान्यपि निशम्य च यावत् फलं समाप्नोति तावदाप्नोति मन्त्रतः षण्णवत्यश्च करणी यावती तृप्तिदिश्यते पितॄणां तावती प्रीतिः मन्त्रराजस्य जायते अपुत्रस्य गतिर्नास्ति इति स्मृत्या यदीरितं तत्तु लक्ष्मीनृसिंहस्य भक्तिमात्रावगोचरम् सर्वाणि तर्कमीमांसा शास्त्राणि परिहाय वै नृसिंहस्मरणाल्लोके तारकं भवतारकम् अपार भववाराब्धौ सततं पततां नृणां नृसिंहमन्त्रराजोऽयं नाविको भाष्यते बुधेः यमपाशेन बद्धानां पङ्गुं वै तिष्ठतां नृणां नृसिंहमन्त्रराजोऽयं ऋषयः परिकीर्तितः भवसर्पेण दृष्टाणां विवेकागतचेतसां नृसिंहमन्त्रराजोऽयं गारुडो मन्त्र उच्यते अज्ञानतमसां नृणा मन्धवद्भान्तचक्षुषां नृसिंहमन्त्रराजोऽयं प्रयासं परिकीर्तितः तापत्रयाग्निदग्धानां छाया संश्रयमिच्छतां नृसिंहमन्त्रराजश्च भक्तमानसपञ्चरम् नृसिंहो भास्करो भूत्वा प्रकाशयति मन्दिरम् वेदान्तवनमध्यस्था हरिणी मृग इष्यते नृसिंह नीलमेघस्य सन्दर्शन विशेषतः मयूरा भक्तिमन्तश्च नृत्यन्ति प्रीतिपूर्वकम् अन्यत्र निर्गता बाला मातरं परिलोकय यथा यथा हि तुष्यन्ते नृसिंहस्यावलोकनात् श्रीमन्नृसिंहपादाब्जं नत्वा रङ्गप्रवेशिता मदीय बुद्धिवनिता नटी नृत्यति सुन्दरी श्रीमन्नृसिंहपादाब्ज मधुपीत्वा मदोन्मदः मदीया बुद्धिमालोक्य मूढा निन्दति माधवम् श्रीमन्नृसिंहपादाब्ज रेणुं विधिसुवक्षणं मदीयचित्तसंहोऽयं मनोवश्यं न याति मे श्रीनृसिंह पितामह्यं माता च नरकेसरी वर्तते ताबुभौ नित्यं रौवहं पर्यामि वै सत्यं सत्यं पुनः सत्यं नृसिंह शरणं मम अहो भाग्यं नारसिंहो गतिर्मम श्रीमन्नृसिंहपादाब्ज द्वन्द्वं मे हृदये सदा वर्ततां वर्ततां नित्यं दृढभक्तिं प्रयच्छ मे नृसिंह तुष्टो भक्तोऽयं भुक्तिं मुक्तिं प्रयच्छति नृसिंह हृदयं यस्तो पठे नित्यं समाहितः नृसिंहस्त्वं समाप्नोति नृसिंहः सम्प्रसीदति त्रिसन्ध्यं यः पठे नित्यं मन्दवारे विशेषतः राजद्वारे सभास्थाने सर्वत्र विजयी भवेत् यम यम चिन्तयते कामं तं तं प्राप्नोति निश्चितम् इह लोके शुभान् कामान् परत्र च पराङ्गितम् श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिनि केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे श्रीलक्ष्मी नृसिंह स्तोत्रम् श्रीनृसिंहः परं ब्रह्म श्रीनृसिंहः परशिवः नृसिंहः परमो विष्णुः नृसिंहः सर्वदेवता
नृशब्देनोच्यते जीवः सिंहशब्देन च स्वरः तयोरैक्यं श्रुतिप्रोक्तं यः पश्यति स पश्यति नृसिंहदेव जायन्ते लोकः स्थावरजङ्गमाः नृसिंहेनैव जीवन्ते नृसिंहे प्रविशन्ति च नृसिंहो विश्वमुत्पाद्य प्रविश्य तदनन्तरं राजभिक्षुस्वरूपेण नृसिंहस्य स्मरन्ति ये नृसिंहात् परमं नास्ति नृसिंहं कुलदेवतं नृसिंहभक्ता ये लोके ते ज्ञानीनमितितराः विरक्तादयया युक्ताः सर्वभूतसमीक्षणाः न्यस्तसंसारयोगेन नृसिंहं प्राप्नुवन्ति ते माहात्म्यं यस्य सर्वे अपि वदन्ति निगमागमाः नृसिंहः सर्वजगतां कर्ता भोक्ता न चापरः नृसिंहो जगतां हेतुः बहिर्याया अवलम्बनः मायया वेदितात्मा च सुदर्शनसमाक्षरः वासुदेवो मयातीतो नारायणसमप्रभ निर्मलो निरहङ्कारो निर्माल्यो यो निरञ्जनः सर्वेषां चापि भूतानां हृदयाम्भोजवासकः अतिश्रेष्ठः सदानन्दो निर्विकारो महामतिः चराचरस्वरूपी च चराचरनियामकः सर्वेश्वरः सर्वकर्ता सर्वात्मा सर्वगोचरः नृसिंह एव यः साक्षात् प्रत्यगात्मा न संशयः केचिन मूढा वदन्त्येवमवतारमनीश्वरम् नृसिंह परमात्मानं सर्वभूतनिवासिनं तस्य दर्शनमात्रेण सूर्यस्यालोकवद् भवेत् सर्वं नृसिंह एवेति सङ्ग्रहात्मा सुदुर्लभः नारसिंहः परं देवं नारसिंहो जगद्गुरुः नृसिंहेति नृसिंहेति प्रभाते ये पठन्ति च तेषां प्रसन्नो भगवान् मोक्षं सम्यक् प्रयच्छति ओंकारेभ्यश्च पूतात्मा ओंकारैकप्रबोधितः ओंकारो मन्त्रराजश्च लोके मोक्षप्रदायकः नृसिंहभक्ता ये लोके निर्भया निर्विकारकाः तेषां दर्शनमात्रेण सर्वपापः प्रमुच्यते सकारो जीववाची स्यादिकारः परमेश्वरः हकाराकार येरैक्यं महावाक्यं ततो भवेत् ओंकारजा प्रेतमुक्तिः काश्यां मरणं तथा नृसिंहस्मरणादेव मुक्तिर्भवति नान्यथा तस्मात् सर्वप्रयत्नेन मन्त्रराजमीति ध्रुवं सर्वेषां चापि वेदानां देवतानां तथैव च सर्वेषां चापि शास्त्राणां तात्पर्यं नृहरौ हरः श्रीरामपतिनीयस्य गोपालस्यापि तापिनः नृसिंहतापनीयस्य कलां नार्हति षोडशीं श्रीमन्मन्त्रराज नृसिंहस्य प्रसादतः नृसिंहो नमस्तुभ्यं नृसिंहः प्रसीद मे नृसिंहो भगवान् माता नृसिंहः पिता मम नृसिंहो मम पुत्रश्च नरकात्त्रायते यतः सर्वदेवात्मको यश्च नृसिंहः प्रकीर्तितः अश्वमेधसहस्राणि वाजपेयशतानि च काशीरामेश्वरादीनि फलान्यपि निशम्य च यावत् फलं समाप्नोति तावदाप्नोति मन्त्रतः षण्णवत्यश्च करणी यावती तृप्तिदिश्यते पितॄणां तावती प्रीतिः मन्त्रराजस्य जायते अपुत्रस्य गतिर्नास्ति इति स्मृत्या यदीरितं तत्तु लक्ष्मी नृसिंहस्य भक्तिमात्रावगोचरम् सर्वाणि तर्कमीमांसा शास्त्राणि परिहाय वै नृसिंह स्मरणाल्लोके तारकं भवतारकम् अपार भववाराब्धौ सततं पततां नृणाम् नृसिंहमन्त्रराजोऽयं नाविको भाष्यते बुधैः यमपाशेन बद्धानां पङ्गुमुपैतिष्ठतां नृणाम् नृसिंहमन्त्रराजोऽयं ऋषयः परिकीर्तितः भवसर्पेण दृष्टाणां विवेकागतचेतसां नृसिंहमन्त्रराजोऽयं गारुडो मन्त्र उच्यते अज्ञानतमसां नृणा मन्धवद्भान्तचक्षुषां नृसिंहमन्त्रराजोऽयं प्रयासं परिकीर्तितः तापत्रयाग्निदग्धानां छाया संश्रयमिच्छतां नृसिंहमन्त्रराजश्च भक्तमानसपञ्चरम् नृसिंहो भास्करो भूत्वा प्रकाशयति मन्दिरम् वेदान्तवनमध्यस्था हरिणी मृग इष्यते नृसिंह नीलमेघस्य सन्दर्शन विशेषतः मयूरा भक्तिमन्तश्च नृत्यन्ति प्रीतिपूर्वकम् अन्यत्र निर्गता बाला मातरं परिलोकय यथा यथा हि तुष्यन्ते नृसिंहस्यावलोकनात्
श्रीमन्नृसिंहपादाब्जं नत्वा रङ्गप्रवेशिता मदीय बुद्धिवनिता नटी नृत्यति सुन्दरी श्रीमन्नृसिंहपादाब्ज मधुपीत्वा मदोन्मदः मदीया बुद्धिमालोक्य मूढा निन्दति माधवम् श्रीमन्नृसिंहपादाब्ज रेणुं विधिसुवक्षणं मदीय चित्तसंहोयं मनोवश्यं न याति मे श्रीनृसिंह पितामह्यं माता च नरकेसरी वर्तते ताबुभौ नित्यं रौवहं पर्यामि वै सत्यं सत्यं पुनः सत्यं नृसिंह शरणं मम अहो भाग्यं नारसिंहो गतिर्मम श्रीमन्नृसिंहपादाब्ज द्वन्द्वं मे हृदये सदा वर्ततां नित्यं दृढभक्तिं प्रयच्छ मे नृसिंह तुष्टो भक्तोऽयं भुक्तिं मुक्तिं प्रयच्छति नृसिंह हृदयं यस्तो पठे नित्यं समाहितः नृसिंहस्त्वं समाप्नोति नृसिंहः सम्प्रसीदति त्रिसन्ध्यं यः पठे नित्यं मन्दवारे विशेषतः राजद्वारे सभास्थाने सर्वत्र विजयी भवेत् यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् इह लोके शुभान् कामान् परत्र च पराङ्गितम् श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दान धर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे श्रीलक्ष्मी नृसिंह स्तोत्रम् श्रीनृसिंहः परं ब्रह्म श्रीनृसिंहः परशिवः नृसिंहः परमो विष्णुः नृसिंहः सर्वदेवता नृशब्देनोच्यते जीवः सिंहशब्देन च स्वरः तयोरैक्यं श्रुतिप्रोक्तं यः पश्यति स पश्यति नृसिंहदेव जायन्ते लोकः स्थावरजङ्गमाः नृसिंहेनैव जीवन्ति नृसिंहे प्रविशन्ति च नृसिंहो विश्वमुत्पाद्य प्रविश्य तदनन्तरं राजभिक्षुस्वरूपेण नृसिंहस्य स्मरन्ति ये नृसिंहात् परमं नास्ति नृसिंहं कुलदेवतम् नृसिंह भक्ता ये लोके ते ज्ञानीनमितितराः विरक्ता दयया युक्ताः सर्वभूतसमीक्षणाः न्यस्तसंसारयोगेन नृसिंहं प्राप्नुवन्ति ते माहात्म्यं यस्य सर्वे अपि वदन्ति निगमागमाः नृसिंहः सर्वजगतां कर्ता भोक्ता न चापरः नृसिंहो जगतां हेतुः बहिर्याया अवलम्बनः मायया वेदितात्मा च सुदर्शन समाक्षरः वासुदेवो मयातीतो नारायण समप्रभ निर्मलो निरहंकारो निर्माल्यो यो निरञ्जनः सर्वेषां चापि भूतानां हृदयाम्भोजवासकः अतिश्रेष्ठः सदानन्दो निर्विकारो महामतिः चराचरस्वरूपे च चराचरनियामकः सर्वेश्वरः सर्वकर्ता सर्वात्मा सर्वगोचरः नृसिंह एव यः साक्षात् प्रत्यगात्मा न संशयः केचिन मूढा वदन्त्येवमवतारमनीश्वरम् नृसिंह परमात्मानं सर्वभूतनिवासिनं तस्य दर्शनमात्रेण सूर्यस्यालोकवद् भवेत् सर्वं नृसिंह एवेति सङ्ग्रहात्मा सुदुर्लभः
नारसिंहः परं देवं नारसिंहो जगद्गुरुः नृसिंहेति प्रभाते ये पठन्ति च तेषां प्रसन्नो भगवान् मोक्षं सम्यक् प्रयच्छति। ओंकारेभ्यश्च पूतात्मा ओंकारैकप्रबोधितः ओंकारो मंत्रराजश्च लोके मोक्षप्रदायकः नृसिंहभक्ता ये लोके निर्भया निर्विकारकाः तेषां दर्शनमात्रेण सर्वपापः प्रमुच्यते। सकारो जीववाची शादिकारः परमेश्वरः हकाराकार येरैक्यं महावाक्यं ततो भवेत्। ओंकारजा प्रेतमुक्तिः काश्यां मरणं तथा नृसिंहस्मरणादेव मुक्तिर्भवति नान्यथा। तस्मात् सर्वप्रयत्नेन मन्त्रराजमीति ध्रुवम् सर्वेषां चापि वेदानां देवतानां तथैव च सर्वेषां चापि शास्त्राणां तात्पर्यं नृहरौ हरः श्रीरामपतिनीयस्य गोपालस्यापि तापिनः नृसिंहतापनीयस्य कलां नार्हति षोडशीं श्रीमन्मन्त्रराज नृसिंहस्य प्रसादतः। नृसिंहो नमस्तुभ्यं नृसिंहः प्रसीद मे नृसिंहो भगवान् माता नृसिंहः पिता मम नृसिंहो मम पुत्रश्च नरकात्रायते यतः सर्वदेवात्मको यश्च नृसिंहः प्रकीर्तितः। अश्वमेधसहस्राणि वाजपेयशतानि च काशीरामेश्वरादीनि फलान्यपि निशम्य च यावत् फलं समाप्नोति तावदाप्नोति मन्त्रतः। षण्णवत्यश्च करणी यावती तृप्तिदिश्यते पितॄणां तावती प्रीतिः मन्त्रराजस्य जायते। अपुत्रस्य गतिर्नास्ति इति स्मृत्या यदीरितं तत्तु लक्ष्मी नृसिंहस्य भक्तिमात्रावगोचरम्। सर्वाणि तर्कमीमांसा शास्त्राणि परिहाय वै नृसिंहस्मरणाल्लोके तारकं भवतारकम्। अपार भववाराब्धौ सततं पततां नृणाम् नृसिंहमन्त्रराजोऽयं नाविको भाष्यते बुधैः यमपाशेन बद्धानां पङ्गुमुपैतिष्ठतां नृणाम् नृसिंहमन्त्रराजोऽयं ऋषयः परिकीर्तितः भवसर्पेण दृष्टाणां विवेकागतचेतसां नृसिंहमन्त्रराजोऽयं गारुडो मन्त्र उच्यते। अज्ञानतमसां नृणा मन्धवद्भान्तचक्षुषां नृसिंहमन्त्रराजोऽयं प्रयासं परिकीर्तितः तापत्रयाग्निदग्धानां छाया संश्रयमिच्छतां नृसिंहमन्त्रराजश्च भक्तमानसपञ्चरम् नृसिंहो भास्करो भूत्वा प्रकाशयति मन्दिरम् वेदान्तवनमध्यस्था हरिणी मृग इष्यते नृसिंह नीलमेघस्य सन्दर्शन विशेषतः मयूरा भक्तिमन्तश्च नृत्यन्ति प्रीतिपूर्वकम् अन्यत्र निर्गता बाला मातरं परिलोकय यथा यथा हि तुष्यन्ते नृसिंहस्यावलोकनात् श्रीमन्नृसिंहपादाब्जं नत्वा रङ्गप्रवेशिता मदीय बुद्धिवनिता नटी नृत्यति सुन्दरी श्रीमन्नृसिंहपादाब्ज मधुपीत्वा मदोन्मदः मदीया बुद्धिमालोक्य मूढा निन्दति माधवम् श्रीमन्नृसिंहपादाब्ज रेणुं विधिसुवक्षणम् मदीय चित्तसंहोऽयं मनोवश्यं न याति मे श्रीनृसिंह पिता मह्यं माता च नरकेसरी वर्तते ताबुभौ नित्यं रौवहं पर्यामि वै सत्यं सत्यं पुनः सत्यं नृसिंह शरणं मम अहो भाग्यं नारसिंहो गतिर्मम श्रीमन्नृसिंहपादाब्ज द्वन्द्वं मे हृदये सदा वर्ततां वर्ततां नित्यं दृढभक्तिं प्रयच्छ मे नृसिंह तुष्टो भक्तोऽयं भुक्तिं मुक्तिं प्रयच्छति नृसिंह हृदयं यस्तो पठे नित्यं समाहितः नृसिंहस्त्वं समाप्नोति नृसिंहः सम्प्रसीदति त्रिसन्ध्यं यः पठे नित्यं मन्दवारे विशेषतः राजद्वारे सभास्थाने सर्वत्र विजयी भवेत् यम यम चिन्तयते कामं तं तं प्राप्नोति निश्चितम् इह लोके शुभान् कामान् परत्र च पराङ्गितम् श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं
त्राहि मां भवसागरा गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दान धर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे श्रीलक्ष्मी नृसिंह स्तोत्रम् श्रीनृसिंहः परं ब्रह्म श्रीनृसिंहः परशिवः नृसिंहः परमो विष्णुः नृसिंहः सर्वदेवता नृशब्देनोच्यते जीवः सिंहशब्देन च स्वरः तयोरैक्यं श्रुतिप्रोक्तं यः पश्यति स पश्यति नृसिंहदेव जायन्ते लोकः स्थावरजङ्गमाः नृसिंहेनैव जीवन्ते नृसिंहे प्रविशन्ति च नृसिंहो विश्वमुत्पाद्य प्रविश्य तदनन्तरं राजभिक्षुस्वरूपेण नृसिंहस्य स्मरन्ति ये नृसिंहात् परमं नास्ति नृसिंहं कुलदेवतं नृसिंहभक्ता ये लोके ते ज्ञानीनमितितराः विरक्ता दयया युक्ताः सर्वभूतसमीक्षणाः न्यस्तसंसारयोगेन नृसिंहं प्राप्नुवन्ति ते माहात्म्यं यस्य सर्वे अपि वदन्ति निगमागमाः नृसिंहः सर्वजगतां कर्ता भोक्ता न चापरः नृसिंहो जगतां हेतुः बहिर्याया अवलम्बनः मायया वेदितात्मा च सुदर्शनसमाक्षरः वासुदेवो मयातीतो नारायणसमप्रभ निर्मलो निरहङ्कारो निर्माल्यो यो निरञ्जनः सर्वेषां चापि भूतानां हृदयाम्भोजवासकः अतिश्रेष्ठः सदानन्दो निर्विकारो महामतिः चराचरस्वरूपी च चराचरनियामकः सर्वेश्वरः सर्वकर्ता सर्वात्मा सर्वगोचरः नृसिंह एव यः साक्षात् प्रत्यगात्मा न संशयः केचिन् मूढा वदन्त्येवमवतारमनीश्वरम् नृसिंह परमात्मानं सर्वभूतनिवासिनं तस्य दर्शनमात्रेण सूर्यस्यालोकवद् सर्वं नृसिंह एवेति सङ्ग्रहात्मा सुदुर्लभः नारसिंहः परं देवं नारसिंहो जगद्गुरुः नृसिंहेति नृसिंहेति प्रभाते ये पठन्ति च तेषां प्रसन्नो भगवान् मोक्षं सम्यक् प्रयच्छति ओंकारेभ्यश्च पूतात्मा ओंकारैकप्रबोधितः ओंकारो मन्त्रराजश्च लोके मोक्षप्रदायकः नृसिंहभक्ता ये लोके निर्भया निर्विकारकाः तेषां दर्शनमात्रेण सर्वपापः प्रमुच्यते सकारो जीववाची स्यादिकारः परमेश्वरः हकाराकार येरैक्यं महावाक्यं ततो भवेत् ओंकारजा प्रेतमुक्तिः काश्यां मरणं तथा नृसिंहस्मरणादेव मुक्तिर्भवति नान्यथा तस्मात् सर्वप्रयत्नेन मन्त्रराजमीति ध्रुवं सर्वेषां चापि वेदानां देवतानां तथैव च सर्वेषां चापि शास्त्राणां तात्पर्यं नृहरौ हरः श्रीरामपतिनीयस्य गोपालस्यापि तापिनः नृसिंहतापनीयस्य कलां नार्हति षोडशीं श्रीमन्मन्त्रराज नृसिंहस्य प्रसादतः नृसिंहो नमस्तुभ्यं नृसिंहः प्रसीद मे नृसिंहो भगवान् माता नृसिंहः पिता मम नृसिंहो मम पुत्रश्च नरकात्त्रायते यतः सर्वदेवात्मको यश्च नृसिंहः प्रकीर्तितः अश्वमेधसहस्राणि वाजपेयशतानि च काशीरामेश्वरादीनि फलान्यपि निशम्य च यावत् फलं समाप्नोति तावदाप्नोति मन्त्रतः षण्णवत्यश्च करणी यावती तृप्तिदिश्यते पितॄणां तावती प्रीतिः मन्त्रराजस्य जायते अपुत्रस्य गतिर्नास्ति इति स्मृत्या यदीरितं तत्तु लक्ष्मी नृसिंहस्य भक्तिमात्रावगोचरं
सर्वाणि तर्कमीमांसा शास्त्राणि परिहाय वै नृसिंह स्मरणाल्लोके तारकं भवतारकम् अपार भववाराब्धौ सततं पततां नृणां नृसिंहमन्त्रराजोऽयं नाविको भाष्यते बुधैः यमपाशेन बद्धानां पङ्गुमुवे तिष्ठतां नृणां नृसिंहमन्त्रराजोऽयं ऋषयः परिकीर्तितः भवसर्पेण दृष्टाणां विवेकागतचेतसां नृसिंहमन्त्रराजोऽयं गारुडो मन्त्र उच्यते अज्ञानतमसां नृणा मन्धवद्भान्तचक्षुषां नृसिंहमन्त्रराजोऽयं प्रयासं परिकीर्तितः तापत्रयाग्निदग्धानां छाया संश्रयमिच्छतां नृसिंहमन्त्रराजश्च भक्तमानसपञ्चरं नृसिंहो भास्करो भूत्वा प्रकाशयति मन्दिरं वेदान्तवनमध्यस्था हरिणी मृग इष्यते नृसिंह नीलमेघस्य सन्दर्शन विशेषतः मयूरा भक्तिमन्तश्च नृत्यन्ति प्रीतिपूर्वकम् अन्यत्र निर्गता बाला मातरं परिलोकय यथा यथा हि तुष्यन्ते नृसिंहस्यावलोकनात् श्रीमन्नृसिंहपादाब्जं नत्वा रङ्गप्रवेशिता मदीय बुद्धिवनिता नटी नृत्यति सुन्दरी श्रीमन्नृसिंहपादाब्ज मधुपीत्वा मदोन्मदः मदीया बुद्धिमालोक्य मूढा निन्दति माधवं श्रीमन्नृसिंहपादाब्ज रेणुं विधिसुवक्षणं मदीय चित्तसंहोऽयं मनोवश्यं न याति मे श्रीनृसिंह पिता मह्यं माता च नरकेसरी वर्तते ताबुभौ नित्यं रौवहं पर्यामि वै सत्यं सत्यं पुनः सत्यं नृसिंह शरणं मम अहो भाग्यं नारसिंहो गतिर्मम श्रीमन्नृसिंहपादाब्ज द्वन्द्वं मे हृदये सदा वर्ततां नित्यं दृढभक्तिं प्रयच्छ मे नृसिंह तुष्टो भक्तोऽयं भुक्तिं मुक्तिं प्रयच्छति नृसिंह हृदयं यस्तो पठे नित्यं समाहितः नृसिंहस्त्वं समाप्नोति नृसिंहः सम्प्रसीदति त्रिसन्ध्यं यः पठे नित्यं मन्दवारे विशेषतः राजद्वारे सभास्थाने सर्वत्र विजयी भवेत् यम यम चिन्तयते कामं तं तं प्राप्नोति निश्चितम् इह लोके शुभान् कामान् परत्र च पराङ्गितम्।